श्रीमद्वाल्मीकि रामायणं सुन्दरकाण्डम् 21 सर्गः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच। ततः शनैः दुःखार्ता रुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिम् एव पतिव्रता। तृणम् अन्तरतः कृत्वा प्रत्युवाच शुचिस्मितान् निवर्तय मनोमत्तः स्वजने प्रीयतां मनः न मां प्रार्थयितुं युक्तः त्वं सिद्धिम् इव पापकृत् अकार्यं न मया कार्यम् एकपत्न्या विगर्हितं कुलं सम्प्राप्तया पुण्यं कुले महति जातया एवमुक्त्वा तु वैदेही रावणं तं यशस्विनी रावणं पृष्ठतः कृत्वा भूयः वचनम् अब्रवीत्। न अहम् औपयिकी भार्या परभार्या सती तव साधु धर्मम् अवेक्षस्व साधु साधुव्रतं चर यथा तव यथान्येषां रक्ष्या निशाचर आत्मानम् उपमां कृत्वा स्वेषु दारेषु रम्यताम् अतुष्टं स्वेषु दारेषु चपलं चपल इन्द्रियं नयन्ति निकृतिप्रज्ञं परदाराः पराभवम् इह सन्तः न वा सन्ति सतो वा न अनुवर्तसे यथा हि विपरीता ते बुद्धिः आचारवर्जिता वचः मिथ्या प्रणीतात्मा पथ्यम् उक्तं विचक्षणैः राक्षसानाम् अभावाय त्वं वा न प्रतिपद्यसे अकृतात्मानम् आसाद्य राजानम् अनये रथं समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च तथैव त्वां समासाद्य लङ्का रत्नौघ संकुला अपराधा तव एकस्य न चिरात् विनशिष्यति स्वकृतैः हन्यमानस्य रावण अदीर्घदर्शिनः अभिनन्दन्ति भूतानि विनाशे पापकर्मणः एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः दिश्या एतद्व्यसनं प्राप्तः रौद्र इत्येव हर्षिताः शक्या लोभयितुं न अहम् ऐश्वर्येण धनेन वा अनन्या राघवेण अहं भास्करेण यथाप्रभा उपदाय भुजं तस्य लोकनाथस्य सत्कृतं कथं नाम उपदास्यामि भुजम् अन्यस्य कस्यचित् अहम् औपैकी भार्या तस्य एव च धरापतेः व्रतस्नातस्य विद्येव विप्रस्य विदितात्मनः साधु रावण रामेण मां समानय दुःखितां वने वासितया सार्धं करेणो इव गजाधिपं मित्रम् औपैकं कर्तुं रामः स्थानं परीप्सता बन्धं च अनिच्छता घोरं त्वया असौ पुरुषर्षभः विदितः सर्वधर्मज्ञः शरणागतवत्सलः तेन मैत्री भवतु ते यदि जीवितुमिच्छसि प्रसादयस्व त्वं चैनं शरणागतवत्सलं मां च अस्मै प्रयतः भूत्वा निर्यातयितुमर्हसि एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघुत्तमे अन्यथा त्वं हि कुर्वाणः परां प्राप्स्यसि च आपदं वर्जयेत् वज्रमुत्सृष्टं वर्जयेत् अन्तकश्चिरं त्वद्विदं न तु संक्रुद्धः लोकनाथः स राघवः रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं शतक्रतु विसृष्टस्य निर्घोषम् अर्शनेरिव इह शीघ्रं सुपर्वाणः ज्वलित आस्या इव उरगाः ईशवः निपतिष्यन्ति रामलक्ष्मणलक्षिताः रक्षांसि निहरिष्यन्तः पुर्याम् अस्यां न संशयः असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः राक्षसेन्द्र महासर्पान् स रामगरुडः महान् उद्धरिष्यति वेगेन वैनतेय इव उरगान् अपनिष्यति मां भर्ता त्वत्तः शीघ्रम् अरिन्दमः असुरेभ्यः श्रियं दीप्तं विष्णुस्त्रिभिः इव क्रमैः जनस्थाने हतस्थाने निहते रक्षसाम्बले अशक्तेन त्वया रक्षः कृतम् एतत् असाधु वै आश्रमं तत्तयोः शून्यं प्रविश्य नरसिंहयोः गोचरं गतयोः भ्रात्राः अपनीता त्वया अधम न हि गन्धमुपाग्राय रामलक्ष्मणयोः त्वया शक्यं सन्दर्शने स्थातुं शुना शार्दूलयोः इव तस्य ते विग्रहेताभ्यां युगग्रहणम् अस्थिरं वृत्रस्य इव इन्द्रबाहुभ्यां बाहोः एकस्य विग्रहे क्षिप्रं तव स नाथः मे रामः सौमित्रिणा सह
तोयम् अल्पम् इव आदित्यः प्राणान् आदास्यते शरैः गिरिं कुबेरस्य गतो अथवा आलयं सभां गतो वा वरुणस्य राज्ञः असंशयं दाशरथेः विमोक्ष्यसे महाद्रुमः कालगतो अशनेः इव। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे एकविंशः सर्गः। सीतारामाभ्यां नमः। 22 सर्गः। सीताया वचनं श्रुत्वा परिश्रं राक्षसेश्वरः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यथा यथा सान्त्वयिता वश्यः स्त्रीणां तथा तथा यथा यथा प्रियं क्वक्ता परिभूतः तथा तथा सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः द्रवतः मार्गमासाद्य हयानिव सुसारथिः वामकामः मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् तु अनुक्रोशः स्नेहश्च किल जायते एतस्मात् कारणात् न त्वां घातयामि वरानने वदार्हाम् अवमानार्हां मिथ्याप्रव्रजने रथां परुषाणि हि वाक्यानि यानि यानि ब्रवीमि मां तेषु वदः युक्तः तव मैथिली दारुणः। एवमुक्त्वा तु वैदेहीं रावणः राक्षसाधिपः क्रोधसंभ्रमसंयुक्तः सीताम् उत्तरमब्रवीत् 2 मासौ रक्षितव्यौ मे यो अवधिस्थे मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनि 2 ऊर्ध्वं तु मासाभ्यां भर्तारं माम् अनिच्छति मम त्वां प्रातराशार्थे सूदाः चेत्स्यन्ति खण्डशः तां वर्ष्यमाणां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्याः ताः विषेदुः विकृतेक्षणाः ओष्ठप्राकारैः अपराः नेत्रैर्वक्त्रैः तथा अपराः सीताम् आश्वासयामासुः तर्जितां तेन रक्षसा ताभिः आश्वासिता सीता रावणं राक्षसाधिपम् उवाच आत्महितं वाक्यं वृत्तशौटीर्य गर्वितं नूनं न ते जनः कश्चिद् अस्मिन् निःश्रेयसि स्थितः निवारयति यो न त्वां कर्मणो अस्मात् विगर्हितात् मां हि धर्मात्मनः पत्नीं शचीम् इव शचीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेत् मनसापि कः राक्षस अधम रामस्य भार्याम् अमिततेजसः उक्तवानसि यत्पापं क्व गतः तस्य मोक्षसे यदा दृप्तश्च मातङ्गः शशश्च सहितो वने तथा द्विरदवद् रामः त्वं नीच्छ शशवत् स्मृतः स त्वम् इक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे चक्षुषः विषये तस्य न यावत् उपगच्छसि इमे ते नयने क्रूरे विकृते कृष्णपिङ्गले चितौ न पतिते कस्मात् माम् अनार्य निरीक्षतः तस्य धर्मात्मनः पत्नी स्मृशा दशरथस्य च कथं व्याहरतः मां ते न जिह्वा पाप शीर्यति असन्देशात् रामस्य तपसश्च अनुपालनात् न त्वं कुर्मि दशग्रीव भस्मार्क तेजसा न अपकर्तुम् अहं शक्या तस्य रामस्य धीमतः विधिः तव वदार्थाय विहितः न अत्र संशयः शूरेण धनदभ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माच्चित् दारश्चौर्यं त्वया कृतं सीताया वचनं श्रुत्वा रावणः राक्षसाधिपः विवृत्य नयने क्रूरे जानकीम् अन्ववैक्षत नीलजीमूतसङ्काशः महाभुज शिरोधरः सिंह सत्त्वगतिः श्रीमान् दीप्तजिह्वा उग्रलोचनः शलाग्रमुकुट प्रांशुः चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरः तप्त अङ्गदविभूषणः शोणीस्तो सूत्रेण मगता मेचकेन सुसंवृतः अमृत उत्पादने नब्धः भुजंगेन इव मंदरः ताभ्यां स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे अचलसङ्काशः शृङ्गाभ्याम् इव मंदरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोकाभ्याम् इव अचलः स कल्पवृक्षप्रतिभः वसन्त इव मूर्तिमान् श्मशान चैत्यप्रतिभः भूषितो अपि भयङ्करः अवेक्षमाणः वैदेहीं कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्ग इव निःश्वसन् अनयेन अभिसम्पन्नम् अर्थहीनम् अनुवृते नाशयामि अहम् अद्य त्वां सूर्यः सन्ध्यामिव ओजसा इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्ददर्श ततः सर्वा राक्षसी घोरदर्शनाः एकाक्षीमेककर्णां च कर्णप्रावरणां तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीम् अकर्णिकां हस्तिपद्दी अश्वपदौ च गोपदीं पादचूलिकाम् एकाक्षीमेकपादीं च पृथुपादीम् अपादिकाम् अतिमात्रशिरोग्रीवाम् अतिमात्रकुशोदरीम् अतिमात्र आस्यनेत्रां च दीर्घजिह्वा नखाम् अपि अनासिकां सिंहमुखीं गोमुखीं सूकरीमुखीं यथा मद्वशगा सीता
क्षिप्रं भवति जानकी तथा कुरुत राक्षस्यः सर्वाः क्षिप्रं समेत्य वा प्रतिलोम अनुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीं दण्डस्य उद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीं प्रति गर्जत उपगम्य ततः क्षिप्रं जानकी राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवम् इदं वचनमब्रवीत् मया क्रीडा महाराज सीतया किं तव अनया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनम् अस्या महाराज न देवा भोगसत्तमान् विदधति अमरश्रेष्ठाः तव बाहुबलार्जितान् अकामां कामयानस्य शरीरम् उपतप्यते इच्छतीं कामयानस्य प्रीतिः भवति शोभना एवमुक्तस्तु राक्षस्य उच्छिप्तः ततो बलि प्रहसन्मेघसङ्काशः राक्षसस्य न्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं जलद्भास्करसङ्काशं प्रविवेश निवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च तास्ततः परिवार्य दशग्रीवं प्रविशुः ताः गृहोत्तमं स मैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभत्स्य रावणः विहाय सीतां मदनेन मोहितः स्वयमेव वेश्म प्रविवेश रावणः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 12 सर्गः। सीतारामाभ्यां नमः। 13 सर्गः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वाः राक्षसीः निर्जगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनः अन्तःपुरं गते राक्षस्यः भीमरूपास्ताः सीतां सम् अभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्छिताः परं पर्षयावाचा वैदेहीम् इदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीते न बहुमन्यसे ततस्तु एकजडा नाम राक्षसी वाक्यमब्रुवेदामन्त्र्य क्रोधतां राज्ञी सीतां करतलोदरीं प्रजापतीनां षण्णां तु चतुर्थो अयं प्रजापतिः मानसः ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तु तेजस्वी महिषी मानससुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रः विशालाक्षी रावणः शत्रुरावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गी वाक्यं किं न अनुमन्यसे ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवृत्य नयने कोपात् मार्जार सदृश ईक्षणा येन देवाः 33 देवराजश्च निर्जितः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि वीर्य उत्सिक्तस्य शूरस्य सङ्ग्रामेषु अनिवर्तिनः बलिनः वीर्ययुक्तस्य भार्या त्वं किं न लिप्स्यसे प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वाम् उपैष्यति रावणः समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं तद् उत्सृज्य त्वाम् उपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्भीमवीर्येण नागाः गन्धर्वदानवाः निर्जिताः समरे येन सते पार्श्वमुपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमर्थं राक्षसेन्द्रस्य भार्या त्वं न इच्छसे अधमे ततस्तां दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यः न तपति भीतः यस्य स मारुतः न वाति स्म आयत अपाङ्गी किं त्वं तस्य न तिष्ठसे पुष्पवृष्टिं च तरवः मुमुचुः यस्य वै भयात् शैलाः शुश्रुवुः पानीयं जलदाश्च यदा इच्छति तस्य नैऋतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्यार्थे रावणस्य हि साधु ते तत्त्ववतः देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 13 सर्गः। सीतारामाभ्यां नमः। 14 सर्गः। ततः सीतां समस्ताः ताः राक्षस्यः विकृताननाः परिश अनर्हाम् ऊचुः तद् वाक्यम् अप्रियं किं त्वम् अन्तःपुरे सीते सर्वभूतमनोरमे महार्घशयनोपेते न वासम् अनुमन्यसे मानुषी मानुषस्य एव भार्या त्वं बहुमन्यसे प्रत्याहर मनोरामात् नैवं जातो भविष्यति त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भत्तारम् उपसङ्गम्य विहरस्व यथा सुखं मानुषी मानुषं तं तु रामम् इच्छसि शोभने राज्याद्भ्रष्ट
भ्रष्टम् असिद्धार्थं विक्लवन्तम् अनिन्दिते राक्षसीनां वच श्रुत्वा सीता पद्मनिवेक्षणा नेत्राभ्यामश्नुपूर्णाभ्याम् इदं वचनमब्रवीत् यद् इदं लोकविद्विष्टम् उदाहरत संगताः न एतत् मनसि वाक्यं मे किल्बिषं प्रतितिष्ठति न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वाः न करिष्यामि वो वचः दीनो वा राजहीनो वा यो मे भर्ता स मे गुरुः तं नित्यम् अनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शशि महाभागा शक्रं सम उपतिष्ठति अरुन्धति वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथा अगस्त्यं शुकन्या च्यवनं तथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासं मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमीपतिम् अनुव्रता तथा अहम् इक्ष्वाकु वरं रामं पतिम् अनुव्रता सीताया वचनं श्रुत्वा राक्षस्यः क्रोधमूर्छिताः भर्त्सयन्ति स्म परुषैः वाक्यैः रावणचोदिताः अवलीनः स निर्वाक्यः हनुमान् शिंशुपाद्रुमे सीता सन्तर्जयन्तीः ताः राक्षसीः अश्रुणोत्कपिः ताम् अभिक्रम्य संरब्धाः वेपमानां समन्ततः वृषं संलिलुः दीप्तान् प्रलम्बान् दशरच्छदान् ऊचुश्च परमक्रुद्धाः प्रगृह्य आशु परश्वदान् न इयमर्हति भर्तारं रावणं राक्षसाधिपं सा भर्त्स्यमाना भीमाभिः राक्षसीभिः वराङ्गना सा बाष्पम् अपमार्जन्ति शिंशुपां ताम् उपागमत् ततः तां शिंशपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिन अम्बरवासिनीं भर्त्सयान् चक्रिरे भीमाः राक्षस्यः तथा ताः समन्ततः ततस्तु विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिता कराळा निर्नतोदरी सीते पर्याप्तमेतद्भर्तुः स्नेहः प्रदर्शितः सर्वत्र अतिकृतं भद्रे व्यसनाय उपकल्पते परितुष्टास्मि भद्रं ते मानुषः ते कृतो विधिः ममापि तु वचपत्यं ब्रुवन्त्याः कुरु मैथिली रावणं भज भर्तारं सर्वरक्षसां विक्रान्तम् आपतन्तं च सुरेशम् इव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियवादिनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्य अंगरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति लोकानां सर्वेषाम् ईश्वरी भव अग्नेः स्वाहा यथा देवी शचीव इन्द्रस्य शोभते किं ते रामेण वैदेही कृपणेन गत आयुषा एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वाः त्वां भक्षयिष्यामहे वयम् अन्या तु विकटा नाम लम्बमान पयोदरा अब्रवीत् कुपिता सीतां मुष्टिमुद्यम्य तर्जति बहूनि अप्रतिरूपाणि वचनानि सुदुर्मदे अनुक्रोशात् मृदुत्वाच्च सोडानि तव मैथिली न च नः कुरुषे वाक्यं हितं कालपुरस्कृतम् आनीतासि समुद्रस्य पारम् अन्यैः दुरासदम् रावण अंतपुरे घोरे प्रविष्टा च असि मैथिली रावणस्य गृहे रुद्धा अस्माभिः तु अभिरक्षिता न त्वां शक्तः परित्रातुम् अपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिली अलम् अश्नुनिपातेन त्यज शोकम् अनर्थकं भज प्रीतिं प्रकर्षं च त्यजन्ति नित्यदैन्यतां सीते राक्षसराजेन परिक्रीड यथा सुखं जानीमहे यथा भीरु स्त्रीणां यौवनम् अध्रुवं यावत् न ते व्यतिक्रामेत तावत् सुखम् अवाप्नुहि उद्यानानि च रम्याणि पर्वत उपवनानि च सह राक्षसराजेन चर त्वं मदिरेक्षणे श्रीसहस्राणि ते देवी वशे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं सर्वरक्षसाम् उत्पाट्य वा ते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रूरदर्शना भ्रामयन्ती महत्शूलम् इदं वचनमब्रवीत् इमां हरिणशावाक्षीं त्रास उत्कम्पपयोदरां रावणेन हतां दृष्ट्वा दौर्हृदः मे महान् अयं यकृत्प्लीहं महत्क्रोडं हृदयं च स बान्धवं गात्राणि अपि तथा शीर्षं खादयेयम् इति मे मतिः ततस्तु प्रगसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्याः नृशंसायाः पीड्यामः किम् अस्यते निवेद्यतां ततो राज्ञे मानुषी सा मृता इति न अत्र कश्चन सन्देहः खादथ इति
सः वक्ष्यति। ततस्तो अजामुखी नाम राक्षसी वाक्यमब्रवीत्। विषस्य इमां ततः सर्वान् समान् कुरुतपिण्डकान् विभजाम ततः सर्वाः विवादः मे न रोचते। पेयमानीयतां क्षिप्रं माल्यं च विविधं बहु। ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत्। अजामुख्या यदुक्तं वै तदेव मम रोचते। सुरा च आनीयतां क्षिप्रं सर्वशोकविनाशिनी। मानुषं मांसमास्वाद्य नृत्यामः अथ निकुम्बिलाम्। एवं निर्भत्स्यमाना सा तीता सुरसुतोपमा राक्षसीभिः विरूपाभिः धैर्यमुत्सृज्य रोदिति। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 24 सर्गः। सीतारामाभ्यां नमः। 25 सर्गः। अथ तासां वदन्तीनां परुषं दारुणं बहु। राक्षसीनाम् असौम्यानां रुरोध जनकात्मजा। एवमुक्ता तु वैदेही राक्षसीभिः मनस्विनी। उवाच परमत्रस्ता बाष्पगद्गदया गिरा। न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं खादत मां सर्वाः न करिष्यामि वोवचः। सा राक्षसी मध्यगता सीता सुरसुतोपमा। न शर्मलेभे शोकार्ता रावणेन एव भर्सिता। वेपतेसम् अधिकं सीता विशन्तीव अङ्गम् आत्मनः। वने यूतपरिभ्रष्टा मृगी कोकैः इव अर्दिता। सा तु अशोकस्य विपुलां शाखाम् आलम्ब्य पुष्पितां। चिन्तयामास शोकेन भर्तारं भग्नमानसा। सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः। चिन्तयन्ती न शोकस्य तदा अन्थम् अधिगच्छति। सा वेपमाना पतिता प्रभाते कदली यथा। राक्षसीनां भयत्रस्ता विवर्णवदना अभवत्। तस्याः सा दीर्घबहुला वेपन्त्याः सीतया तदा। ददृशे कम्पिता वेणी व्यालीव परिसर्पति। सा निःश्वसन्ती शोकार्ता कोप उपगतचेतना। आर्ता व्यसृजत् अश्रूणि मैथिली विललापः। हा राम इति च दुःखार्ता। हा पुनर्लक्ष्मण इति च। हा श्वश्रु मम कौसल्ये। हा सुमित्रे इति भामिनी। लोकप्रवादः सत्यो अहं पण्डितैः समुदाहृतः। अकाले दुर्लभः मृत्युः स्त्रिया वा पुरुषस्य वा। यत्र अहम् आभिः क्रूराभिः राक्षसीभिः ऐह अर्दिता। जीवामि हीना रामेण मुहूर्तम् अपि दुःखिता। एषा अल्पपुण्या कृपणा विनशिष्यामि अनाथवत्। समुद्रमध्ये नौः पूर्णा वायुवेगैः इव आहता। भर्तारं तम् अपश्यन्ती राक्षसी वशमागता। सीदामि खलु शोकेन कूलं तोयगतं यथा। तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं। धन्याः पश्यन्ति मेनातं कृतज्ञं प्रियवादिनं। सर्वथा तेन हीनाया रामेण विदितात्मना। तीक्ष्णं विषमिव आसाद्य दुर्लभं मम जीवनं। कीदृशं तु महापापं मया देहान्तरे कृतं। तेन इदं प्राप्यते घोरं महादुःखं सुदारुणं। जीवितं त्यक्तुमिच्छामि शोकेन मगतावृता। राक्षसीभिश्च रक्षन्त्या रामो न आसाद्यते मया। दिग् अस्तु खलु मानुष्यं दिग् अस्तु परवश्यतां। न शक्यं यत् परित्यक्तुम् आत्मच्छन्देन जीवितम्। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 25 सर्गः। सीतारामाभ्यां नमः। 26 सर्गः। प्रसक्ता अश्रुमुखी तु एवं ब्रुवती जनकात्मजा। अधोगतमुखी बाला विलप्तुम् उपचक्रमे। अन्तम् उन्मत्तैव प्रमत्तैव भ्रान्तचित्तेव शोचति। उपावृत्ता किशोरीव विचेष्टन्ति महीतले। राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमथ्य अहम् आनीता क्रोशति बलात्। राक्षसी वशम् आपन्ना भर्त्स्यमाना च दारुणं। चिन्तयन्ती सुदुःखार्ता न अहं जीवितुमुत्सहे। न हि मे जीवितेन अर्थः नैव अर्थैः न च भूषणैः। वसन्त्या राक्षसी मध्ये विना रामं महारथम्। अश्मसारम् इदं नूनम् अथवापि अजरामरम्। हृदयं मम येन इदं न दुःखेन विशीर्यते। धिङ् माम् अनार्याम् असतीं या अहं तेन विना कृतां। मुहूर्तम् अपि जीवामि जीवितं पापजीविका। चरणेन अपि सव्येन न स्पृशेयं निशाचरं। रावणं किं पुनरहं कामयेयं विगर्हितं। प्रत्याख्यानं न जानाति न आत्मानं न आत्मनः कुलं। यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति। छिन्ना भिन्ना प्रभिन्ना वा दीप्ता वा अग्नौ प्रदीपिता। रावणं न उपतिष्ठेयं किं प्रलापेन वश्चिरम्।
ख्यातः प्राज्ञः कृतज्ञश्च स अनुक्रोशश्च राघवः सद्वृत्तः निरनुक्रोशः शङ्के भाग्यसंक्षयात् राक्षसानां जनस्थाने सहस्राणि 14 एकेन एव निरस्तानि स मां किं न अभिपद्यते निरुद्धारावणेन अहम् अल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विरोधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निगतः स मां किं न अभिपद्यते कामं मध्ये समुद्रस्य लङ्का इयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधो भविष्यति किं नु तत्कारणं येन रामो दृढपराक्रमः रक्षसा अपहृतं भार्याम् इष्टां यो न अभिपद्यते इहस्तां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि च तेजस्वी दर्शनां मर्शयिष्यति हृता इति मां यो अधिगम्य राघवाय निवेदयेत् गृध्रराजोऽपि स रणे रावणेन निपातितः कृतं कर्म महत्तेन मां तथा अभ्यवपद्यथा तिष्ठता रावणवधे वृद्धेन अपि जटायुषा यदि मामिह जानीयात् वर्तमानां हि राघवः अद्य बाणैः अभिकृतः कुर्यात् लोकम् अराक्षसं निर्दहेच्च पुरीं लङ्कां निर्दहेच्च महा उदधिं रावणस्य च नीचस्य कीर्तिं नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यथा अहम् एवं रुदति तथा भूयः न संशयः अन्विष्य रक्षसां लङ्कां कुर्यात् राम स लक्ष्मणः न हि ताभ्यां रिपुः दृष्टः मुहूर्तमपि जीवति चिता धूम आकुलपथा गृध्रमण्डलमण्डिता अचिरेण एव कालेन श्मशानसदृशी भवेत् अचिरेण एव कालेन प्राप्स्यामि येन मनोरथं दुष्प्रस्थानो अयम् आभाति सर्वेषां वः विपर्ययः यादृशानि तु दृश्यन्ते लङ्कायाम् अशुभानि तु अचिरेण एव कालेन भविष्यति हतप्रभा नूनं लङ्का हते पापे रावणे राक्षसाधिपे शोषं येष्यति दुर्दशा प्रमदा विधवा यथा पुण्य उत्सव समृद्धा च नष्टभर्त्री स राक्षसा भविष्यति पुरी लङ्का नष्टभर्त्री यथा अङ्गना नूनं राक्षसकन्यानां रुदतीनां गृहे गृहे शोष्यामि न चिरादेव दुःखार्तानाम् इह ध्वनिं स अन्धकारा हतद्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः यदि नाम स शूरो मां रामः रक्तान्तलोचनः जानीयात् वर्तमानां यां राक्षसस्य निवेशने अनेन तु नृशंसेन रावणेन अधमेन मे समयो यस्तु निर्दिष्टः तस्य कालो अयमागतः स च मे विहितः मृत्युः अस्मिन् दुष्टेन वर्तते अकार्यं येन जानन्ति नैऋताः पापकारिणः अधर्मातो महा उत्पाताः भविष्यति हि साम्प्रतं न एते धर्मं विजानन्ति राक्षसाः पिशिताशनाः ध्रुवं वापात् प्रातराशार्थं राक्षसः कल्पयिष्यति सा अहं कथं करिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनम् अपश्यन्ति सुदुःखिता क्षिप्रं वैव स्वतं देवं पश्येयं पतिना विना न अजानात् जीवतीं रामः स मां भरतपूर्वजः जानन्तौ तु न कुर्यातां न उर्व्यां हि परिमार्गणं नूनं ममैव शोकेन स वीरः लक्ष्मण अग्रजः देवलोकं इतः यातः त्यक्त्वा ते देहं महीतले धन्या देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये वीरं रामं राजीवलोचनम् अथवा न हि तस्य अर्थः धर्मकामस्य धीमतः मया रामस्य राजर्षेः भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्ति अदृश्यतः नाशयन्ति कृतज्ञास्तु न रामः नाशयिष्यति किं वा मयि अगुणाः केचित् किं वा भागक्षयो हि मे या हि सीता वरार्हेण हीना रामेण भामिनी श्रेयो मे जीवितात् मर्तुं विहीनाया महात्मना रामात् अक्लिष्टचारित्रात् शूरात् शत्रुनिबर्हणात् अथवा न्यस्तशस्त्रौ तौ वने मूलफलाशनौ भ्रातरौ हि नरश्रेष्ठौ चरन्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना घातितौ शूरौ भ्रातरौ रामलक्ष्मणौ सा अहम् एवं विधे काले मर्तुमिच्छामि सर्वतः न च मे विहितः मृत्युः अस्मिन् दुःखे अतिवर्तति धन्याः खलु
महात्मानः मुनयः सत्यसम्मताः जितात्मानः महाभागाः येषां न स्म प्रिये प्रियात् न सम्भवेत् दुःखम् अप्रियात् अधिकं भवेत् ताभ्यां हि ते वियुज्यन्ते नमस्तेषां महात्मनां सा अहं त्यक्ता प्रियेण एव रामेण विदितात्मना प्राणान् त्यक्ष्यामि पापस्य रावणस्य गतावशम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 26 सर्गः सीतारामाभ्यां नमः। 27 सर्गः इत्युक्ता सीतया घोरं राक्षस्यः क्रोधमूर्छिताः काश्चिज्जग्मुः तदा तद् आख्यातुं रावणस्य दुरात्मनः ततः सीतामुपागम्य राक्षस्यः भीमदर्शनाः पुनः परिशम् एकार्थम् अनर्थार्थम् अथ अब्रुवन् अद्य इदानीं तव अनार्ये सीते पापनिश्चये राक्षसः भक्षयिष्यन्ति मांसम् एतत् यथा सुखं सीतां ताभिः अनार्याभिः दृष्ट्वा सन्तर्जितां तदा राक्षसी त्रिजटा वृद्धा प्रबुद्धा वाक्यमब्रवीत् आत्मानं खादत अनार्याः न सीतां भक्षयिष्यत जनकस्य सुताम् इष्टां स्नुषां दशरथस्य च स्वप्नो हि अद्य मया दृष्टः दारुणो रोमहर्षणः राक्षसानाम् अभावाय भर्तुः अस्याः भवाय च एवमुक्ताः त्रिजटया राक्षस्यः क्रोधमूर्छिताः सर्वा एव अब्रुवन् भीताः त्रिजटां ताम् इदं वचः कथयस्व त्वया दृष्टः स्वप्नो अयं कीदृशो निशि तासां श्रुत्वा तु वचनं राक्षसीनां मुख उद्गतम् उवाच वचनं काले त्रिजटा स्वप्नसंशितं गजदन्तमयीं दिव्यां शिबिकाम् अन्तरिक्षगां युक्तां वाजिसहस्रेण स्वयम् आस्थाय राघवः शुक्लमाल्याम्बरधरः लक्ष्मणेन समागतः स्वप्ने च अद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं श्वेतपर्वतम् आस्थिता रामेण सङ्गता सीता भास्करेण प्रभायता राघवश्च पुनर्दृष्टः चतुर्दन्तं महागजम् आरूढः शैलसङ्काशं चकास सह लक्ष्मणः ततस्तु सूर्यसङ्काशौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ ततस्तस्य नगस्य अग्रे हि आकाशस्तस्य दन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्दमाश्रिता भर्तुरङ्कात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यो मया दृष्टा पाणिभ्यां परिमार्जति ततस्ताभ्यां कुमाराभ्याम् आस्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः पाण्डुरषभयुक्तेन रथेन अष्टयुजा स्वयम् इह उपयातः काकुत्स्थः सीतया सह भार्यया शुक्लमाल्याम्बरधरः लक्ष्मणेन सह आगतः ततो अन्यत्र मया दृष्टः रामः सत्यपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरां दिशमालोच्य प्रस्थितः पुरुषोत्तमः एवं स्वप्ने मया दृष्टः रामः विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया न हि रामः महातेजाः शक्यः जेतुं सुरासुरैः राक्षसैर्वापि च अन्यैर्वा स्वर्गः पापजनैरिव रावणश्च मया दृष्टः मुण्डस्थैलसमुच्चितः रक्तवासाः पिबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकात् अद्य रावणः पतितश्चितौ कृष्यमाणः स्त्रिया मुण्डः तद्दृष्टः कृष्णाम्बरः पुनः रथेन करयुक्तेन रक्तमाल्यानुलेपनः पिबन् स्थैलं हसनृत्यं भ्रान्तचित्त आकुलेन्द्रियः गर्दभेन ययौ शीघ्रं दक्षिणां दिशम् आस्थितः पुनरेव मया दृष्टः रावणः राक्षसेश्वरः पतितः अवाक्षिरा भूमौ गर्दभात् भयमोहितः सहसा उत्थाय सम्भ्रान्तः भयार्तः मदविह्वलः उन्मत्तरूपः दिग्वासा दुर्वाक्यं प्रलपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमं मलपङ्गं प्रविश्य आशु मग्नः तत्र स रावणः प्रस्थितः दक्षिणाम् आशां प्रविष्टः अखर्दमं ह्रदं कण्ठे बद्ध्वा दशग्रीवं प्रमदा रक्तवासिनी कालीकर्दमलिप्ताङ्गी दिशं याम्यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णः महाबलः रावणस्य सुता सर्वे
मुण्डास्थैलसमुचिताः वराहेण दशग्रीवः शिशुमारेण च इन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयातो दक्षिणां दिशम् एकः तत्र मया दृष्टः श्वेतच्छत्रः विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिनिर्घोषैः नृत्यगीतैः अलङ्कृतः आरुह्य शैलसङ्काशं मेघस्तनितनिस्वनं चतुर्दन्तं गजं दिव्यम् आस्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धं वैगायसमुपस्थितः समाजश्च महान्वृत्तः गीतवादित्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्का च इयं पुरी रम्या स वाजीरथकुञ्जरा सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेन अभिरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रमत्ताश्च प्रहसन्त्यः महास्वनाः लङ्कायां भस्मरूक्षायां सर्वाः राक्षसयोषितः कुम्भकर्णादयः च इमे सर्वे राक्षसपुङ्गवाः रक्तं निवसनं गृह्य प्रविष्टा गोमयहृदम् अपगच्छत पश्यध्वं सीताम् आप्नोति राघवः घातयेत् परम अमर्षि युष्मान् सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासम् अनुव्रतां भर्सितां तर्जितां वापि न अनुमन्स्यति राघवः तद् अलं क्रूरवाक्यैश्च सान्त्वमेव अभिधीयताम् अभियाचाम वैदेहीं एतद् हि मम रोचते यस्याः हि एवं विधः स्वप्नः दुःखितायाः प्रदर्श्यते सा दुःखैः बहुभिः मुक्ता प्रियं प्राप्नोति अनुत्तमं भर्सितामपि याचध्वं राक्षस्यः किं विवक्षया राघवात् हि भयं घोरं राक्षसानामुपस्थितं प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा अलं एषा परित्रातुं राक्षस्यः महतोभयात् अपि च अस्याः विशालाक्ष्याः न किञ्चित् उपलक्ष्ये विरूपमपि च अङ्गेषु सुसूक्ष्मम् अपि लक्षणं छाया इव छाया वैगुण्यमात्रं तु शङ्के दुःखम् उपस्थितम् दुःखार्हम् इमां देवीं वैहायसम् उपस्थिताम् अर्थसिद्धिं तु वैदेह्याः पश्यामि अहम् उपस्थितां राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतम् एतत्तु श्रोतुम् अस्याः महत्प्रियं दृश्यते च स्फुरच्चक्षुः पद्मपत्रम् इव आयतम् ईषद्धि हृषितः वा अस्या दक्षिणाया हि अदक्षिणः अकस्मादेव वैदेह्याः बाहुः एकः प्रकम्पते करेणुहस्तप्रतिभः सव्यश्च ऊरुः अनुत्तमः वेपन् कथयतीव अस्याः राघवं पुरतस्थितं पक्षी च शाखानिलयं प्रविष्टः पुनः पुनश्च उत्तम सान्त्ववादी सुस्वागतं वाचमुदीरयाणः पुनः पुनश्चोदयतीव हृष्टः ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद् यदि तथ्यं भवेयं शरणं हि वः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 27 सर्गः सीतारामाभ्यां नमः। 28 सर्गः सा राक्षसेन्द्रस्य वचो निशम्य तद्रावणस्य अप्रियम् अप्रियार्था सीता वितत्रासयतां वनान्ते सिंहाभिपन्ना गजराजकन्या सा राक्षसी मध्यगता च भीरुः वाग्भिः वृषं रावणतर्जिता च कान्तारमध्ये विजने विसृष्टा बालेव कन्या विललापसीता सत्यं बतेदं प्रवदन्ति लोके न अकालमृत्युः भवति इति सन्तः यत्राहमेवं परिभत्स्यमाना जीवामि अस्मात् क्षणमपि अपुण्या सुखाद्विहीनं बहुदुःखपूर्णम् इदं तु नूनं हृदयं स्थिरं मे विदीर्यते यत् न सहस्रदा अद्य वज्राहतं शृङ्गम् इव अचलस्य न एव अस्ति नूनं मम दोषमत्र वन्द्याहम् अस्य अप्रियदर्शनस्य भावं न च अस्य अहम् अनुप्रदातुम् अलं द्विजः मन्त्रम् इव अद्विजाय
तस्मिन् आगच्छति लोकनाथे गर्भस्थजन्तोः इव शल्यकृन्तः नूनं मम अङ्गानि अचिरादनार्यः शस्त्रैः शितैः चेत्स्यति राक्षसेन्द्रः दुःखं वदेदं ननु दुःखितायाः मासौ चिराय अभिगमिष्यतो द्वौ बद्धस्य वध्यस्य जता निशान्ते राजोपराधात् इव तस्करस्य हा राम हा लक्ष्मण हा सुमित्रे हा राम मातः सख मे जनन्यः एषा विपद्यामि अहमल्पभाग्या महार्णवेनौरिव मूढवाता तरस्विनौ धारयता मृगस्य सत्त्वेन रूपं मनुजेन्द्रपुत्रौ नूनं विशस्तौ मम कारणार्थौ सिंहर्षभौ द्वौ इव वैद्युतेन नूनं सकालो मृगरूपधारी मामल्पभाग्यां लुलुबे तदानीं यत्र आर्यपुत्रौ विससर्जमूढा रामानुजं लक्ष्मणपूर्वजं च हा राम सत्यव्रतदीर्घबाहो हा पूर्णचन्द्रपरिमाननवक्त्र हा जीवलोकस्य हितप्रियश्च वन्द्यां न मा वेत्सि हि राक्षसानाम् अनन्यदेवत्वं इयं क्षमा च भूमौ च शय्या नियमश्च धर्मे पतिव्रतात्वं विफलं मम इदं कृतं कृतघ्नेषु इव मानुषाणां मोगो हि धर्मश्चरितो मम अयं तथैकपत्नीत्वम् इदं निरर्थकं या त्वां न पश्यामि कृशा विवर्णा हीना त्वया सङ्गमने निराशा पितुर्निदेशं नियमेन कृत्वा वनात् निवृत्तश्चरितव्रतश्च स्त्रीभिस्तु मन्ये विपुलेक्षणाभिः संरंस्यसे वीतभयः कृतार्थः अहं तु राम त्वयि जातकामा चिरं विनाशाय निबद्धभावा मोगं चरित्वा तपोव्रतं च त्यक्षामि जीवितम् अल्पभाग्याम् सञ्जीवितं क्षिप्रमहं त्यजेयं विषेण शस्त्रेण शितेन वापि विषस्य दाता न तु मे अस्ति कश्चित् शस्त्रस्य वा वेश्मनि राक्षसस्य शोकाभिदप्ता बहुधा विचिन्त्य सीता अथ वेणीग्रथनं गृहीत्वा उद्बध्य वेणी उद्ग्रथनेन शीघ्रम् अहं गमिष्यामि यमस्य मूलम् उपस्थिता सा मृदु सर्वगात्री शाखां गृहीत्वा च नगस्य तस्यास्तु रामं परिचिन्तयन्त्या रामानुजं स्वं च कुलं शुभ अङ्ग्याः तस्याभिशोकानि तदा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूवुः पुरापि सिद्धानि उपलक्षितानि इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 28 सर्गः सीतारामाभ्यां नमः 39 सर्गः तथागतां तां व्यतीतामनिन्दितां व्यतीतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि बेजिरे नरं श्रिया जुष्टमिव उपसेविनः तस्या शुभं वामम् अरालपक्ष्मम् राज्यावृतं कृष्णविशालशुक्लं प्रास्पन्दत एकं नयनं सुकेश्याः मीनागतं पद्ममिव अभिताम्रं भुजश्च चारु अञ्चितवृत्तपीनः परार्घ्यकालागरुचन्दनार्कः अनुत्तमेन अद्युषितः प्रियेण चिरेण वामः समवेपिताशो गजेन्द्रहस्तप्रतिमश्च पीनः तयोर्द्वयोः संहतयोस्तु जातः प्रस्पन्दमानः पुनरूरुः अस्याः रामं पुरस्तात् स्थिताम् आचचक्षे शुभं पुनर्हेमसमानवर्णम् ईषद्रजोद्वस्तम् इव अतुल अक्ष्याः वासस्थितायाः शिखराग्रदन्त्याः किञ्चित् परिस्रंसत चारुगात्र्याः एतैर्निमित्तैरपरैश्च सुभ्रूः संचोदिता प्रागपि साधुसिद्धैः वात आतपक्लान्तम् इव प्रनष्टं वर्षेण बीजं प्रतिसञ्जहर्ष तस्या पुनर्बिम्बफलोपमोष्ठं सुअक्षिभ्रूकेशान्तम् अरालपक्ष्म वक्त्रं बभासे सितशुक्लदंष्ट्रम् राहुर्मुखाच्छन्द्र इव प्रमुक्तः सावीतशोका व्यपनीततन्द्र शान्तज्वरा हर्ष विबुद्धसत्त्वा अशोभत आर्या वदनेन शुक्ले शीतांशुना
रात्रिरिव उदितेन इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 39 सर्गः। सीतारामाभ्यां नमः। 30 सर्गः। हनुमानपि विक्रान्तः सर्वं शुश्राव तत्त्वतः। सीतायाः त्रिजटयाश्च राक्षसीनां च तर्जितम् अवेक्षमाणः तां देवीं देवतामिव नन्दने। ततो बहुविधां चिन्तां चिन्तयामास वानरः। यां कपीनां सहस्राणि सुबहूनि अयुतानि च दिक्षु सर्वासु मार्गन्ते सा इयम् आसादिता मया। चारेण तु सुयुक्तेन शत्रोः शक्तिमवेक्षता गूढेन चरता तावत् अवेक्षितम् इदं मया। राक्षसानां विशेषश्च पुरी च इयं निरीक्षिता। राक्षसाधिपतेः अस्य प्रभावः रावणस्य च यथा तस्य अप्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहम् आश्वासयामि येन पूर्णचन्द्रनिवारणाम् अदृष्टदुःखां दुःखस्य न हि अन्तम् अधिगच्छतीं। यदि हि अहं सतीं येन शोकोपगतचेतनाम् अनाश्वास्य गमिष्यामि दोषवत् गमनं भवेत्। गते हि मयि तत्र इयं राजपुत्री यशस्विनी परित्राणम् अपश्यन्ति जानकी जीवितं त्यजेत्। यथा च स महाबाहुः पूर्णचन्द्रनिवारणः समाश्वासयितुं न्यायः सीता दर्शनलालसः निशाचरीणां प्रत्यक्षम् अक्षमं च अभिभाषितं। कथं नो खलु कर्तव्यम् इदं कृष्णगतो हि अहम् अनेन रात्रिशेषेण यदि न आश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्षति जीवितं। रामस्तु यदि पृच्छेत् मां किं मां सीता अब्रवीत् वचः किम् अहं तं प्रतिब्रूयाम् असम्भाष्य सुमध्यमां सीता सन्देशरहितं माम् इतः त्वरया गतं निर्दकेत् अपि काकुत्स्थः क्रोधतीव्रेण चक्षुषा। यदि वा उद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थम् आगमनं तस्य स सैन्यस्य भविष्यति। अन्तरं तु अहम् आसाद्य राक्षसीनाम् अवस्थितः शनैः आश्वासयामि अद्य सन्तापबहुलाम् इमाम्। अहं हि अतितनुश्चैव वानरश्च विशेषतः वाचं च उदाहरिष्यामि मानुषीम् इह संस्कृतां। यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति। अवश्यमेव वक्तव्यं मानुषं वाक्यम् अर्थवत् मया सान्त्वयितुं शक्या न अन्यथा इमम् अनिन्दिता। सा इयम् आलोक्य मे रूपं जानकी भाषितं तदा रक्षोभिः त्रासिता पूर्वं भूयः त्रासम् उपैष्यति। ततो जातपरित्रासा शब्दं कुर्यात् मनस्विनी जानानामा विशालाक्षी रावणं कामरूपिणं। सीतया च कृते शब्दे सहसा राक्षसी गणः नानाप्रहरणः घोरः समय्यात् अन्तकोपमः। ततो मां सम्परिक्षिप्य सर्वतो विकृताननाः वदे च ग्रहणे चैव कुर्युः यत्नमहाबलाः। तं मां शाखाप्रशाखाश्च स्कन्धांश्च उत्तमशाखिनां दृष्ट्वा तु परिधावन्तं भवेयुः परिशङ्किताः। मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यः भयवित्रस्ताः भवेयुः विकृतस्वराः। ततः कुर्युः सम् आह्वानं राक्षसाम् अपि राक्षसेन्द्रनियुक्तानां राक्षसेन्द्रनिवेशने। ते शूलशरनिस्त्रिंश विविध आयुधपाणयः आपतेयुः विमर्दे अस्मिन् वेगेन उद्वेगकारणात् समृद्धः तैस्तु परितः विधवे राक्षसं बलं शक्नुयां न तु सम्प्राप्तुं परं महोदधेः। मां वा गृह्णीयुः आवृत्य बहवः शीघ्रकारिणः स्यादियं च अग्रहीतार्था मम च ग्रहणं भवेत्। हिंसा अभिरुचयः किं स्युः इमां वा जनकात्मजां विपन्नं स्यात् ततः कार्यं रामसुग्रीवयोः इदम् उद्देशे नष्टमार्गे अस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी। विशस्ते वा गृहीते वा रक्षोभिः मयि संयुगे न अन्यं पश्यामि रामस्य सहायं कार्यसाधने विमृशंश्च न पश्यामि यो हते मयि वानरः। शतयोजनविस्तीर्णं लङ्घयेत् महा उदधिं कामं हन्तुं समर्थो
अस्मि सहस्राणि अपि रक्षसां न तु शक्ष्यामि अहं प्राप्तुं परं पारं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निःसंशयं कार्यं कुर्यात् प्राज्ञः असंशयम् एष दोषः महान् हि स्यात् मम सीता अभिभाषणे प्राणत्यागश्च वैदेह्याः भवेत् अनभिभाषणे भूतश्च अर्थाः विरुध्यन्ति देशकालविरोधिताः विक्लमं दूतमासाद्य तमः सूर्योदये यथा अनर्थान्तरे बुद्धिः निश्चितापि न शोभते गादयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं मम लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् कथं नु खलु वाक्यं मे शृणुयात् न उद्विजेच्छ इति सञ्चिन्त्य हनुमान् चकारमतिमान्मतिं रामम् अक्लिष्टकर्माणं सुबन्धुम् अनुकीर्तयन् न येनाम् उद्वेजयिष्यामि तद्बन्धुगत चेतनाम् इक्ष्वाकूणां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुरां प्रब्रुवन् गिरं श्रद्धास्यति यथा सीता तथा सर्वं समाददे इति स बहुविधं महाप्रभावः जगदिपतेः प्रमदाम् अवेक्षमाणः मधुरम् अविततं जगादवाक्यं द्रुमविटपान्तरम् आस्थितः हनुमान् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 30 सर्गः सीतारामाभ्यां नमः।